देवी भागवतान्तर्गतं श्रीशिवसहस्रनाम स्तोत्रम्। भगीरथ उवाच। ॐ नमस्ते पार्वतीनाथ देवदेव परात्पर अच्युतानघपञ्चास्य भीमास्य रुचिरानना व्याघ्राजिनधरानन्त पारावार विवर्जिता पञ्चानन महासत्त्व महाज्ञानमय प्रभो अजितामितदुर्धर्ष विश्वेश परमेश्वर विश्वात्मन् विश्वभूतेश विश्वाश्रय जगत्पते विश्वोपकारिन् विश्वैक धाम विश्वाश्रयाश्रया विश्वाधार सदानन्द विश्वानन्द नमोऽस्तु ते। सर्व सर्व विज्ञान विवर्जित सुरोत्तमा सुरवन्द्य सुरस्तुत्य सुरराज सुरोत्तमा सुरपूज्य सुरध्येय सुरेश्वर सुरान्तका सुरारिमर्दक सुरा श्रेष्ठतेस्तु नमो नमः। त्वं शुद्धः शुद्धबोधश्च शुद्धात्मा जगतां पतिः शम्भुः स्वयंभूरत्युग्र उग्रकर्मोग्रलोचनः उग्रप्रभावश्चात्युग्र मर्दकोत्युग्ररूपवान् उग्रकण्ठः शिवः शान्तः सर्वशान्तिविधायकः सर्वार्थदः शिवाधारः शिवाय निरमित्रजेत् शिवदः शिवकर्ता च शिवहन्ता शिवेश्वरः शिशुः शैशवयुक्तश्च पिङ्गकेशो जटाधरः गङ्गाधरकपर्दी च जटाजूटविराजितः जटिलो जटिलाराध्यः सर्वदोन्मत्तमानसः उन्मत्तकेश उन्मत्त उन्मत्तानामधीश्वरः उन्मत्तलोचनो भीमस्त्रिनेत्रो भीमलोचनः बहुनेत्रो द्विनेत्री च रक्तनेत्रः सुनेत्रकः दीर्घनेत्रश्च पिङ्गाक्षः सुप्रभाख्यः सुलोचनः सोमनेत्रोऽग्निनेत्राख्यः सूर्यनेत्रः सुवीर्यवान् पद्माक्षः कमलाक्षश्च नीलोत्पलदलेक्षणः सुलक्षणः शूलपाणिः कपाली कपिलेक्षणः व्याघूर्णनयनो धूर्तो व्याघ्रचर्माम्बरावृतः श्रीकण्ठो नीलकण्ठाख्यः शितिकण्ठः सुकण्ठकः चन्द्रचूडश्चन्द्रधरश्चन्द्रमौलिः शशाङ्कधृत् शशिकान्तः शशाङ्काभः शशाङ्काङ्कितमूर्धजः शशाङ्कवदनो वीरो वरदो वरलोचनः शरच्चन्द्रसमाभासः शरदिन्दुसमप्रभः कोटिसूर्यप्रतीकाशश्चन्द्रास्यश्चन्द्रशेखरः अष्टमूर्तिर्महामूर्तिर्भीममूर्तिर्भयानकः भयदाता भयत्राता भयहर्ता भयोज्झितः निर्भूतो भूतवन्द्यश्च भूतात्मा भूतभावनः कौपीनवासा दुर्वासा विवासाः कामिनीपतिः करालः कीर्तिदो वैद्यः किशोरः कामनाशनः कीर्तिरूपः कुन्तधारी कालकूटकृताशनः कालकूटः सुरूपी च कुलमन्त्रप्रदीपकः कलाकाष्ठात्मकः काशी विहारी कुटिलाननः महाकाननसंवासी कालीप्रतिविवर्धनः कालीधरः कामचारी कुलकीर्तिविवर्धनः कामाद्रिः कामुकवरः कार्मुके काममोहितः कटाक्षः कनकाभासः कनकोज्ज्वलगात्रकः कामातुरः क्वणत्पादः कुटिलभ्रुकुटीधरः कार्तिकेयपिता कोक नदभूषणभूषितः खट्वाङ्गयोद्धा खड्गे च गिरीशो गगनेश्वरः गणाध्यक्षः खेटकधृक् खर्वः खर्वतरः खगः खगारूढः खगाराध्यः खेचरः खेचरेश्वरः खेचरत्वप्रदः शोणी पतिः खेचरमर्दकः गणेश्वरो गणपिता। गरिष्ठो गणभूपतिः। गुरुर्गुरुतरो गेयो गङ्गापतिरमर्षणः। गीतप्रियो गीतरतः सुगोप्यो गोपवृन्दपः। गवारूढो जगद्भर्ता गोस्वामी गोस्वरूपकः। गोप्रदो गोधरो गृध्रो गरुत्मान् गोकृतासनः। गोपीशो गुरुतातश्च गुहावासी सुगोपितः। गजारूढो गजास्यश्च गजाजिनधरो ग्रजः। ग्रहाध्यक्षो ग्रहगणो दुष्टग्रहविमर्दकः। मानरूपी गानरतः प्रचण्डो गानविह्वलः। गानमत्तो गुणी गुह्यो गुणक्रमाशयो गुणः। गूढबुद्धिर्गूढमूर्तिर्गूढपादविभूषितः। गोप्ता गोलोकवासी च गुणवान् गुणिनाम्बरः। हरो हरितवर्णाक्षो मृत्युर्मृत्युञ्जयो हरिः। हव्यभूघरिसम्पूज्यो हविर्हविर्भुजाम्बरः। अनादिरादिः सर्वाद्य आदितेयवरप्रदः। अनन्तविक्रमो लोको लोकानां पापहारकः। गीष्पतिः सद्गुणोपेतः सगुणो निर्गुणो गुणी। गुणप्रीतो गुणवरो गिरिजानायको गिरिः। गौरी भरता गुणाढ्यश्च गोश्रेष्ठासनसंस्थितः। पद्मासनः पद्मनेत्रः पद्मतुष्टः सुपद्मकः। पद्मवक्त्रः पक्षकरः पद्मारूढपदाम्बुजः। पद्मप्रियतमः पद्मा लयः पद्मप्रकाशकः। पद्मकाननसंवासः पद्मकाननभञ्जकः। पद्मकाननसंवासी पद्मारण्यकृतालयः। प्रफुल्लवदनः फुल्ल कमलाक्षः प्रफुल्लक्रेत्। फुल्लेन्दीवरसन्तुष्टः प्रफुल्लकमलासनः। फुल्लाम्भोजकरः फुल्ल मानसः पापहारकः। पापापहारी पुण्यात्मा पुण्यकीर्तिः सुपुण्यवान्। पुण्यः पुण्यतमो धन्यः सुपूतात्मा परात्मकः। पुण्येशः पुण्यदः पुण्य निरतः पुण्यभाजनः। परोपकारी पापिष्ठ नाशकः पापहारकः। पुरातनः पूर्वहीनः परद्रोहविवर्जितः। पीवरः पीवरमुखः पीनकायः पुरान्तकः। पाशी पशुपतिः पाश हस्तः पाषाणवित्पतिः। पलात्मकः परोदेता पाशबद्धविमोचकः। पशूनामधिपः पाशच् छेत्ता पाशविभेदकः। पाषाणधारी पाषाण शयानः पाशिपूजितः। पश्वारूढः पुष्पधनुः पुष्पवृन्दसुपूजितः। पुण्डरीकः पीतवासा पुण्डरीकाक्षवल्लभः। पानपात्रकरः पाना मत्तः पानातिभूतकः। पोष्टापोष्टट्टवरः पोतः परित्राताखिलेश्वरः। पुण्डरीकाक्षकर्ता च पुण्डरीकाक्षसेवितः। पल्लवस्थः प्रपीठस्थः पीठभूमिनिवासकः। पिता पितामहः पार्थ प्रसन्नोऽभीष्टदायकः। पितॄणां प्रीतिकर्ता च प्रीतिदः प्रीतिभाजनः। प्रीत्यात्मकः प्रीतिवशे सुप्रीतः प्रीतिकारकः। प्रीतिहृत्प्रीतिरूपात्मन् प्रीतियुक्तस्त्वमेव हि। प्रणतार्तिहरः प्राण वल्लभः प्राणदायकः। प्राणी प्राणस्वरूपश्च प्राणग्राही मुनिर्दयः। प्राणनाथः प्रीतमनाः सर्वेषां प्रपितामहः। वृद्धः प्रवृद्धरूपश्च प्रेतः प्रणविनाम्बरः। पराधीशः परं ज्योतिः परनेत्रः परात्मकः। पारुष्यरहितः पुत्री पुत्रदः पुत्ररक्षकः। पुत्रप्रियः पुत्रवश्यः पुत्रवत् परिपालकः। परित्राता परावासः परचेताः परेश्वरः। पतिः सर्वस्य सम्पाल्यः पवमानः परोऽन्तकः। पुरः पुरुहूतश्च त्रिपुरारिः पुरान्तकः। पुरन्दरोति सम्पूज्यः प्रधर्षो दुष्प्रधर्षणः। पटुः पटुतरः प्रौढः प्रपूज्यः पर्वतालयः। पुलिनस्थः पुलस्त्याख्यः पिङ्गचक्षुः प्रपन्नगः। अभिरूरसिताङ्गश्च चण्डरूपः सिताङ्गकः। सर्वविद्याविनोदश्च सर्वसौख्ययुतः सदा। सुखहर्ता सर्वसुखी सर्वलोकैकपावनः। सदावनः सारदश्च सुसिद्धः शुद्धरूपकः। सारः सारतरः सूर्यः सोमः सर्वप्रकाशकः। सोममण्डलधारी च समुद्रसिन्धुरूपवान्। सुरज्येष्ठः सुरश्रेष्ठः सुरासुरनिषेवितः। सर्वधर्मविनिर्मुक्तः सर्वलोकनमस्कृतः। सर्वाचारयुतः सौरः शाक्तः परमवैष्णवः। सर्वधर्मविधानज्ञः सर्वाचारपरायणः। सर्वरोगप्रशमनः सर्वरोगापहारकः। प्रकृष्टात्मा महात्मा च सर्वधर्मप्रदर्शकः। सर्वसम्पद्युतः सर्वसम्पद्दानसमीक्षणः। सहास्यवदनो हास्य युक्तः प्रहसिताननः। साक्षी समक्षवक्ता च सर्वदर्शी समस्तवेत्। सकलज्ञः समर्थज्ञः सुमनाः शैवपूजितः। शोकप्रशमनः शोक हन्ता शोच्यः शुभान्वितः। शैलज्ञः शैलजानाथः शैलनाथः शनैश्चरः। शशाङ्कसदृशज्योतिः शशाङ्कार्धविराजितः। साधुप्रियः साधुतमः साध्वीपतिरलौकिकः। शून्यरूपः शून्यदेह शून्यस्थः शून्यभावनः। शून्यगामी शमशानस्थः शमशानाधिपतिः सुवाक्। शतसूर्यप्रभः सूर्यः सूर्यदीप्तः सुरारिः। शुभान्वितः शुभतनुः शुभबुद्धिः शुभात्मकः। शुभान्विततनुः शुक्ल तनुः शुक्लप्रभान्वितः। सुशुक्लः शुक्लदशनः शुक्लाभः शुक्लमाल्यधृत्। शुक्लपुष्पप्रियः शुक्ल वसनः शुक्लकेतनः। शेषालङ्करणः शेष रहितः शेषवेष्टितः। शेषारूढः शेषशायी शेषाङ्गदविराजितः। सतीप्रियः साशङ्कश्च समदर्शी समाधिमान्। सत्सङ्गी सत्प्रियः सङ्गी निसङ्गी सङ्गवर्जितः। सहिष्णुः शाश्वतैश्वर्यः सामगानरतः सदा। सामवेत्ता साम्यतरः श्यामापतिरशेषभोक्। तारिणीपतिराताम्र नयनस्त्वरिता प्रियः। तारात्मकस्त्वग्वसनस्तरुणीरमणो रतः। तृप्तिरूपस्तृप्तिकर्ता तारकारिनिषेवितः। वायुकेशो भैरवेशो भवानीशो भवान्तकः। भवबन्धुरभवहरो भवबन्धनमोचकः। अभिभूतोऽभिभूतात्मा सर्वभूतप्रमोहकः। भुवनेशो भूतपूज्यो भोगमोक्षफलप्रदः। दयालुर्दीननाथश्च दुस्सहो दैत्यमर्दकः। दक्षकन्यापतिर्दुःख नाशको धनधान्यदः। दयावान् दैवतः श्रेष्ठो देवगन्धर्वसेवितः। नानायुधधरो नाना पुष्पगुच्छविराजितः। नानासुखप्रदो नाना मूर्तिधारी च नर्तकः। नित्यविज्ञानसंयुक्तो नित्यरूपो नीलो नरः। लब्धवर्णो लघुतरो लघुत्वपरिवर्जितः। लोलाक्षो लोकसम्पूज्यो लावण्यपरिसंयुतः। नपुरीन्यासंस्थश्च नागेशो नगपूजितः। नारायणो नारदश्च नानाभरणभूषितः। नगभूतो नग्नदेशो नग्नः सानन्दमानसः। नमस्यो नतनाभिश्च नम्रमूर्धाभिवन्दितः। नन्दिकेशो नन्दिपूज्यो नानानीरजमध्यगः। नवीनबिल्वपत्रौघ तुष्टो नवघनद्युतिः। नन्दः सानन्द आनन्द मयश्चानन्दविह्वलः। नालसंस्थः शोभनस्थः स्वस्थः स्वस्थमतिस्तथा। स्वल्पासनो भीमरुचिर्भुवनान्तकराम्बुदः। आसन्नः सिकतालीनो वृषासीनो वृषासनः। वैरस्य रहितो वार्यो व्रतिव्रतपरायणः। ब्राह्मयो विद्यामयो विद्याभ्यासी विद्यापतिस्तथा। घण्टाकारो घोटकस्थो घोररावो घनस्वनः। घूर्णचक्षुरघूर्णात्मा घोरहासो गभीरधीः। चण्डीपतिश्चण्डमूर्तिश्चण्डो मुण्डी प्रचण्डवाक्। चितासंस्थश्चितावासश्चितिर्दण्डकरः सदा। चिताभस्माभिसंलिप्तश्चितानृत्यपरायणः। चिताप्रमोदी चित्साक्षी चिन्तामणिरचिन्तकः। चतुर्वेदमयश्चक्षुश्चतुराननपूजितः। चीरवासाश्चकोराक्षश्चलन्मूर्तिश्चलेक्षणः। चलत्कुण्डलभूषाढ्यश्चलद्भूषणभूषितः। चलन्नेत्रश्चलत्पादश्चलन्नूपुरराजितः। स्थावरः स्थिरमूर्तिश्च स्थावरेशः स्थिरासनः। स्थापकः स्थैर्यनिरतः स्थूलरूपी स्थलालयः। स्थैर्यातिगः स्थितिपरः स्थाणुरूपी स्थिलाधिपः। ऐहिको मदनार्तश्च महीमण्डलपूजितः। महीप्रियो मत्तरवो मीनकेतुविमर्दकः। मीनरूपो मणिसंस्थो मृगहस्तो मृगासनः। मार्गस्थो मेखलायुक्तो मैथिलीश्वरपूजितः। मिथ्याहीनो मङ्गलदो माङ्गल्यो मकरासनः। मत्स्यप्रियो मधुरगीर्मधुपानपरायणः। मृदुवाक्यपरः सौर प्रियो मोदान्वितस्तथा। मुण्डालिरभूषणो दण्डी उद्दण्डो ज्वललोचनः। असाध्यसाधकः शूर सेव्यः शोकापनोदनः। श्रीपतिः श्रीसुसेव्यश्च श्रीधरः श्रीनिकेतनः। श्रीमतां श्रीस्वरूपश्च श्रीमान् श्रीनिलयस्तथा। श्रीमादिक्लेशरहितः श्रीनिवासः श्रियान्वितः। श्रद्धालुः श्राद्धदेवश्च श्राद्धो मधुरवाक् तथा। प्रलयाग्न्यर्कसङ्काशः प्रमत्तनयनोज्ज्वलः। असाध्यसाधकः शूर सेव्यः शोकापनोदनः। विश्वभूतमयो वैश्व नरनेत्रोऽधिमोहकृत्। लोकत्राणपरोपार गुणः पारविवर्जितः। अग्निजिह्वो द्विजास्यश्च विश्वास्यः सर्वभूतधृक्। खेचरः खेचराधीशः सर्वगः सार्वलौकिकः। सेनानी जनकः शुद्धाब्धिर्वारिक्षोभविनाशकः। कपालविलसद्धस्तः कमण्डलुभृदर्चितः। केवलात्मस्वरूपश्च केवलज्ञानरूपकः। व्योमालयनिवासी च बृहद्व्योमस्वरूपकः। अम्भोजनयनोऽम्भोधि शयानः पुरुषातिगः। निरालम्बोऽवलम्बश्च सम्भोगानन्दरूपकः। योगनिद्रामयो लोक प्रमोहापहरात्मकः। बृहद्वक्त्रो बृहन्नेत्रो बृहद्बाहुर्बृहद्बलः। बृहत्सर्पाङ्गदो दुष्ट बृहद्बालविमर्दकः। बृहद्भुजबलोन्मत्तो बृहत्तुण्डो बृहद्वपुः। बृहदैश्वर्ययुक्तश्च बृहदैश्वर्यदः स्वयं। बृहत्सम्भोगसनुष्टो बृहदानन्ददायकः। बृहज्जटाजूटधरो बृहन्माली बृहद्धनुः। इन्द्रियाधिष्ठितः सर्व लोकेन्द्रियविमोहकृत्। सर्वेन्द्रियप्रवृत्तिकृत् सर्वेन्द्रियनिवृत्तिकृत्। प्रवृत्तिनायकः सर्व विपत्तिपरिनाशकः। प्रवृत्तिमार्गनेता त्वं स्वतन्त्रेच्छामयः स्वयं। सत्प्रवृत्तिरतो नित्यं दयानन्दशिवाधरः। क्षितिरूपस्तोयरूपी विश्वतृप्तिकरस्तथा। तर्पस्तर्पणसम्प्रीतस्तर्पकस्तर्पणात्मकः। तृप्तिकारणभूतश्च सर्वतृप्तिप्रसाधकः। अभेदो भेदकोच्छिद्यच्छेदकोच्छेद्य एव हि। अछिन्नधन्वाच्छिन्नेषु रछिन्नध्वजवाहनः। अदृष्टः समधृष्टास्त्रः समधृष्टो बलोन्नतः। चित्रयोधी चित्रकर्मा विश्वसङ्कर्षकः स्वयं। भक्तानामीप्सितकरः सर्वेप्सितफलप्रदः। वाञ्छिताभीष्टफलदो भिन्नज्ञानप्रवर्तकः। बोधनात्मा बोधनार्था। तिगः सर्वप्रबोधकृत्। त्रिजटश्चैकजटिलश्चलज्जूटो भयानकः। जटाटीनो जटाजूट स्पृष्टावरवचः स्वयं। षाण्मातुरस्य जनकः शक्तिः प्रहरताम्बरः। अनर्घास्त्रप्रहारी च नर्घधन्वा महार्घ्यपात्। योनिमण्डलमध्यस्थो मुखयोनिरजृम्भणः। महादृशदृशः श्वेतः श्वेतपुष्पस्त्रगन्वितः। मकरन्दप्रियो नित्यं मासर्तुहायनात्मकः। नानापुष्पप्रसोर्नाना पुष्पैरर्चितगात्रकः। षडङ्गयोगनिरतः सदा योगार्द्रमानसः। सुरासुरनिषेव्याङ्घ्रिर्विलसत्पादपङ्कजः। सुप्रकाशितवक्त्राब्जः सितेतरगलोज्ज्वलः। वैनतेयसमारूढः शरदिन्दुसहस्रवत्। जाज्वल्यमानस्तेजोभिर्ज्वालपुञ्जो यमः स्वयं। प्रज्वलद्विद्युदाभश्च साट्टहासभयङ्करः। प्रलयानलरूपी च प्रलयाग्निरुचिः स्वयं। जगतामेकपुरुषो जगतां प्रलयात्मकः। प्रसीदत्वं जगन्नाथ जगद्योने नमोऽस्तु ते। श्रीमहादेव उवाच। एवं नाम सहस्रेण राज्ञा वै संस्तुतो हरः। प्रत्यक्षमगमत्तस्य सुप्रसन्नमुखाम्बुजः। सतं विलोक्य त्रिदशैकनाथं पञ्चाननं श्वेतरुचिं प्रसन्नं। वृषाधिरूढं भुजगाङ्गदैर्युतं ननर्तराजा धरणी भुजाम्बरः। प्रोवाच चेदं परमेश्वराद्य मे एतानि सर्वाणि सुखार्थकानि। तपश्च होमश्च मनुष्यजन्म यत्त्वां प्रपश्यामि दृशा परेषां। मत्तो न धन्योऽस्ति महीतले वा स्वर्गे यतस्त्वं मम नेत्रगोचरः। सुरासुराणामपि दुर्लभेक्षणः परात्परः पूर्णमयो निरामयः। ततस्तमेवं प्रतिभाषमाणं प्राह प्रपन्नार्तिहरो महेश्वरः। किं ते मनोवाञ्छितमेव विद्यते वृणुष्व तत्पुत्र ददामि तुभ्यं। स चाह पूर्वं कपिलस्य शापतः पातालरन्ध्रे मम पूर्ववंशजाः। भस्मी बभूवुः सगरस्य पुत्रा महाबलादेव समानविक्रमाः। तेषां तु निस्तारणकाम्ययाह्यं गङ्गां धरण्यामभिनेतुमीहे। सा तु त्वदीया परमा हि शक्तिः विनाज्ञया तेन हि याति पृथ्वीं। तदेतदिच्छामि समेत्य गङ्गा शितौ महावेगवती महानदी। प्रविश्य तस्मिन् विवरे महेश्वरी पुनातु सर्वान् सगरस्य पुत्रान्। इत्येवमाकर्ण्य वचः परेश्वरः प्रोवाच वाक्यं क्षितिपालपुङ्गवम्। मनोरथस्तेयमवेहि पूर्णो मम प्रसादादचिराद् भविष्यति। ये चापि मां भक्तित एव मर्त्याः स्तोत्रेण चानेन नृपस्तुवन्ति। तेषां तु पूर्णाः सकला मनोरथा ध्रुवं भविष्यन्ति मम प्रसादात्। श्रीमहादेव उवाच। इत्येवं सवरं लब्ध्वा राजा हृष्टमानस्ततः दण्डवत् प्रणिपत्याह धन्योऽहं त्वत्प्रसादतः। ततश्चान्तर्दधे देवः क्षणादेव महामते। राजा निवृत्तचेतः स बभूव मुनिसत्तमा। राज्ञा कृतमिदं स्तोत्रं सहस्रनामसंज्ञकं। यः पठेत् परया भक्त्या स कैवल्यमवाप्नुयात्। न चेह दुःखं कुत्रापि जायते तस्य नारद। जायते परमेश्वर्यं प्रसादाच्च महेशितुः। महापदि भये घोरे यः पठे स्तोत्रमुत्तमं। शम्भोर्नाम सहस्राख्यं सर्वमङ्गलवर्धनं। महाभयहरं सर्व सुखसम्पत्तिदायकं। समुच्यते महादेव प्रसादेन महाभयात्। दुर्भिक्षे लोकपीडायां देशोपद्रव एव वा। सम्पूज्य परमेशानं धूपदीपादिभिर्मुने। यः पठेत् परया भक्त्या स्तोत्रं नाम सहस्रकं। न तस्य देशे दुर्भिक्षं न च लोकादिपीडनं। न चान्योपद्रवो वापि भवेदेतत् सुनिश्चितं। पर्जन्योऽपि यथा काले वृष्टिं तत्र करोति हि। यत्रेदं पठ्यते स्तोत्रं सर्वपापप्रणाशनं सर्वसस्ययुता पृथ्वी तस्मिन् देशे भवेद् ध्रुवम्। न दुष्टबुद्धिर्लोकानां तत्र स्थानं भवेदपि नाकाले मरणं तत्र प्राणिनां जायते मुने। न हिंस्त्रास्तत्र हिंसन्ते देवदेव प्रसादतः। धन्या देशाः प्रजा धन्या यत्र देशे महेश्वरं सम्पूज्य पार्थिवं लिङ्गं पठेद्यत्रेदमुत्तमम्। चतुर्दश्यां तु कृष्णायां फाल्गुने मासि भक्तितः न पठेत् परमेशस्य नाम्नां दशशताख्यकम्। स्तोत्रमत्यन्तसुखदं न पुनर्जन्म भाग् भवेत्। वायुतुल्यबलो नूनं विहरेद्धरणीतले। धनेशतुल्यो धनवान् कन्दर्पसमरूपवान् विहरेद्देवतातुल्यो निग्रहानुग्रहे शमः। गङ्गायां वा कुरुक्षेत्रे प्रयागे वा महेश्वरं परिपूज्य पठेद्यस्तो स कैवल्यमवाप्नुयात्। काश्यां यस्तु पठेदेतत् स्तोत्रं परममङ्गलं तस्य पुण्यं मुनिश्रेष्ठ किमहं कथयामि ते। एतद् स्तोत्रप्रसादेन स जीवन्नेव मानवः साक्षान्महेशतामेति मुक्तिरन्ते करस्थिता। प्रत्यहं प्रपठेदेतत् बिल्वमूले नरोत्तमः स सालोक्यमवाप्नोति देवदेव प्रसादतः। यो ह्येतत् पाठ्यते स्तोत्रं सर्वपापनिबर्हणं समुच्यते महापापात् सत्यं सत्यं वदामि ते। न तस्य ग्रहपीडा स्यान् नापमृत्युभयं तथा न तं द्विषन्ति राजानो न वा व्याधिभयं भवेत्। पठेदेतद्धृति ध्यात्वा देवदेवं सनातनं सर्वदेवमयं पूर्णं रजताद्रिसमप्रभं प्रफुल्लपङ्कजास्यं च चारुरूपं वृषध्वजं जटाजूटज्वलत्काल कूटशोभितविग्रहं त्रिशूलं डमरो चैव दधानं दक्षवामयोः। द्वीपिचर्माम्बरधरं शान्तं त्रैलोक्यमोहनम्। एवं हृदि नरो भक्त्या विभाव्यैतत् पठेद्यदि इह भुक्त्वा परं भोगं परत्र च महामते। शम्भोः स्वरूपतां याति किमन्यत् कथयामि ते। तत्रैव सद्भक्तियुतः पठेदिदं स्तोत्रं मम प्रीतिकरं परं मुने। मर्त्यो हि योऽन्यः खलु सोऽपि कृच्छ्रं जगत्पवित्रायत एव पापतः। श्रीमहाभागवते उपपुराणे भागीरथ प्रोक्तं शिवसहस्रनाम स्तोत्रं श्रीशिवार्पणमस्तु। ॐ श्री शिवाय नमः।